गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद्भागवते पंचम स्कंधे अथ पंचमो अध्यायः। ऋषभ उवाच। नायं देहो देहभाजां नरलोके कष्टान् कामान् नर्हते विद्भुजां ये तपो दिव्यं पुत्रकायेन सत्वं शुद्धेद्यस्माद् ब्रह्मसौख्यं त्वनन्तं महत्सेवां द्वारमाहुर्विमुक्ते स्तमोद्वारं योषितां सङ्गिसङ्गं महानतस्ते समचित्ताः प्रशान्ता विमन्यवः सुहृदाः साधवो ये वा मयि से कृत सौहृदार्था जनेषु देहं भरवार्तिकेषु ग्रहेषु जायात्मजरातिमत्सु न प्रीतियुक्ता यावदर्थश्च लोके नूनं प्रमत्तः कुरुते विकर्म यदिन्द्रिये प्रीतये आप्रणोति न साधु मन्ये यत आत्मनोऽयम् असन्नपि क्लेशद आशदेहः पराभवस्तावद्बोधजातो यावन्न जिज्ञासत आत्मतत्त्वं यावत् क्रियास्तावद् इदं मनो वै कर्मात्मकं येन शरीरबन्धः एवं मनः कर्मवशं प्रयुक्ते अवेद्ययात्मन्युपधीयमाने प्रीतिर्न यावन्मयि वासुदेवे नमोच्यते देहयोगेन तावत् यदा न पश्यते यथा गुणेऽहं स्वार्थे प्रमत्तः सहसा विपश्चित् गतस्मृतिर्विन्दति तत्र तापानासाध्यमैथुन्यं गारमग्यः पुंसः स्त्रिया मिथुनी भावमेतं तयोर्मिथो हृदयग्रन्थिमाहुः अतो ग्रहक्षेत्रसुताप्तवित्तैर्जनस्य मोहो अयमहं ममेति यदा मनो हृदयग्रन्थिरस्य कर्मानुबद्धो दृढ आश्लथेत तदा जनः सम्परिवर्ततेस्माद् मुक्तः परं यात्यतिहाय हेतुं हंसे गुरौ मयि भक्त्यानुवृत्त्या वितृष्णया द्वन्द्वतितिक्षया च सर्वत्र जन्तोर्व्यसनावगत्या जिज्ञासया तपसेहानिवृत्त्या मत्कर्मभिर्मत्कथया च नित्यं मद्देव सङ्गाद् गुणकीर्तनान्मे निर्वैरसाम्योपशमेन पुत्रा जिहासया देहगेहात्मबुद्धेः अध्यात्मयोगेन विविक्तसेवया प्राणेन्द्रियात्माभिजयेन सच्छ्रद्धया ब्रह्मचर्येण शश्वतसम्प्रमादेन यमेन वाचां सर्वत्र मद्भावविचक्षणेन ज्ञानेन विज्ञानविराजितेन योगेन धृत्युद्यम सत्त्वयुक्तो लिङ्गं व्यपोहेत् कुशलोऽहमाख्यं कर्माशयं हृदयग्रन्थिबन्धम् अवेद्यया साधितं प्रमत्तः अनेन योगेन यथोपदेशं सम्यग् व्यपोह्यो परमेत योगात् पुत्रांश्च शिष्याश्च नृपो गुरुर्वा मल्लोककामो मदनुग्रहार्थः इत्थं विमन्युर्नुस्याद तज्ज्ञान न योजयेत् कर्मसु कर्ममूढान् कं योजयन् मनुजो अर्थं लभेत निपातयन्नष्टदृशं हि गर्त्रे लोकाः स्वयं श्रेयसि नष्टदृष्टिर्योऽर्थान् समीहेत निकामकामः अन्योन्यवैरः सुखलेशहेतोरनन्तदुःखं च न वेदमूढः
कस्तं स्वयं तदभिज्ञो विपश्चित् अविद्यायामन्तरे वर्तमानं दृष्ट्वा पुनस्तं सघृणः कुबुद्धिं प्रयोजयेदुत्पथगं यथान्धम्। गुरुर्न सा स्यात् स्वजनो न सा स्यात् पिता न सा स्यात् जननी न सा स्यात् दैवं न तस्यान्न पतिश्च सा स्यात् न मोचयेद्यः समुपेत मृत्युम्। इदं शरीरं मम दुर्विभाव्यं स्वत्वं हि मे हृदयं यत्र धर्मः पृष्ठे कृतो मे यद् धर्म आराद अतो हि मां वृषभं प्राहुरार्याः। तस्माद् भवन्तो हृदयेन जाताः सर्वे महीयाः सममुं सनाभम् अक्लिष्टबुद्ध्या भर्तं भजध्वं शुश्रूषणं तद्भरणं प्रजानां भूतेषु वीरोद्भय उदुत्तमाये सरीसृपास्तेषु सबोधनिष्ठाः ततो मनुष्याः प्रमथास्ततोऽपि गन्धर्वसिद्धा विबुधानुगाये। देवासुरेभ्यो मघवत्प्रधाना दक्षादयो ब्रह्मसुतास्तु तेषां भवः परः सोऽथ विरिञ्च वीर्यः समत्परोऽहं द्विजदेवदेवः न ब्राह्मणैस्तुलैर्भूतमन्यत् पश्यामि विप्राः किमतः परं तु यस्मिन् रभिः प्रहुतं श्रद्धयाहम् अश्नामि कामं न तथाग्निहोत्रे धृता तनूरुषिति मे पुराणे येनेह सत्त्वं परमं पवित्रं समोदमः सत्यम् अनुग्रहश्च तपस्तितिक्षानुभवश्च यत्र मत्तोऽप्यनन्तात् परतः परस्मात् स्वर्गापवर्गाधिपतिर्न किञ्चित् येषां किमु स्यादितरेण तेषाम् अकिञ्चनानां मयि भक्तिभाजां सर्वाणि मध्येष्णतया भवद्भिर्चराणि भूतानि श्रुता ध्रुवाणि सम्भावितव्यानि पदे पदे वो विवेक्तदृग्भिस्दुहार्हणं मे मनोवचो दृक्कर्णो हि तस्य साक्षात्कृतं मे परिवर्हणं हि विना पुमान्येन महाविमोहात् कृतान्तपाशान्न विमुक्तुमीशेत्। श्री शुक उवाच एवम् अनुशास्य आत्मजान् स्वयम् अनुशिष्टानपि लोकानुशासनार्थं महानुभावः परम सुहृद भगवान् ऋषभ आपदेश उपशमशीलानाम् उपरतकर्माणां महामुनीनां भक्तिज्ञान वैराग्यलक्षणं पारमहंसस्य धर्मम् उपशिक्षमाणः स्वतनयशतज्येष्ठं परम भागवतं भगवज्जनपरायणं भरतं धरणिपालनाय अभिषिञ्च स्वयं भवन एवोर्वरित शरीरमात्र परिग्रह उन्मत्त एव गगन परिधानः प्रकीर्णकेश आत्मन्यारोपिता हवनीयो ब्रह्मावर्तात् प्रब्राज जडान्धमूकबधिर्पिशाचोन्मादकवद् अवधूतवेषोऽभिभाष्यमाणोऽपि जनानां गृहीत मौनव्रतस्तुष्णीं बभूव। तत्र तत्र पुरग्रामा करखेटवाट खरवट शिविर ब्रज घोष सार्थगिरि वनाश्रम आदिष्व अनुपथम अवननिचरापसदैः परभूयमानो मक्षिकाभिरिव वनगजस् तर्जन ताड़नाव मेहनष्ठी वन ग्राव शक्रद्रजः प्रक्षेप पूतिवात दुरुक्तैस्तद् विगणयन्नेन
वा सत्संस्थान एतस्मिन् देहोपलक्षणे सदपदेश उभयानुभव स्वरूपेण स्वमहिमावस्थानेन समारोपिताहम् अभिमान त्वाद् विखण्डितमनाः पृथिवीमेकचरः परिबभ्राम अतिसुकुमारकरचरणोरः स्थल विपुल बाहुवंशगल बदनाद्यवयव विन्यासः प्रकृति सुंदर स्वभाव हास सुमुखो नवनलिन दलायमान शिशिर तारारुणाय नयन रुचिरः सदृश सुभग कपोल कर्ण कंठनासो विगूढ़स्मित बदन महोत्सवेन पूर्वनितानां मनसि कुसुम सरासनम् उपदधानः परागवलंबमान कुटल जटल कपिश केश भूरि भारो अवधूत मलिन निज शरीरेण ग्रह गृहीत इवादृश्यत यर्हि वावशा भगवान् लोकमिमं योगस्याद्धा प्रतीपमिवाचक्षाणस्तत् प्रतिक्रियाकर्म बिभत्सितम् इति व्रतमाजगरमास्थितः शयान एवाश्नाति पिबति खादत्यवहमेहति हदति स्म चेष्टमान् उच्चरित आदिग्धोद्देशः तस्य हा यः पुरीश सुरभि सौगन्ध्यवायुस्तं देशं 10 योजनं समन्तात् सुरभिं चकार एवं गोमृगकाकचर्यया व्रजंस्तिष्ठन्नासीनः शयानः काकमृगगोचरितः पिबति खादत्यवमेहति स्म इति नानायोगचर्याचरणो भगवान् कैवल्यपतिर्ऋषभो अविरत परम महानंदानुभव आत्मनि सर्वेषां भूतानाम् आत्मभूते भगवते वासुदेव आत्मनो अव्यवधानान्तरो दर्भावेन सिद्धं समस्तार्थ परिपूर्णौ योगेश्वर्याणि वैहाय समनोजवान्तर्धान परकाय प्रवेश दूरग्रहणादीनि यदृच्छयोपगतानि नाञ्जसा नृप हृदयेनाभ्यनन्दत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे ऋषभदेवानुचरिते पंचमो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ षष्ठो अध्यायः। राजोवाच ननूनं भगव आत्मा रामाणां योग समीरित ज्ञानावभर्जित कर्म बीजानाम् ऐश्वर्याणि पुनः क्लेशदानि भवितुमर्हन्ति यदृच्छयोपगतानि। ऋषिरुवाच सत्यमुक्तं किन्तुहि वा एके न मनसोद्धा विश्रम्भ मनवस्थानस्य सठकिरात इव संगच्छन्ते तथा चोक्तं न कुर्यात् कर्हिचित् संख्यं मनसि ह्यनवस्थिते यद्विश्रम्भाच्चिराच्चीर्णं च स्कन्दतप ऐश्वरं नित्यं ददाति कामस्य छिद्रं तमनुये अरयः योगिनः कृतमैत्रस्य पत्युर्जायेव पुंश्चले कामो मन्युर्मदो लोभः शोकमोहभयादयः कर्मबन्धश्च यन्मूलः स्वीकुर्यात् को नु तद्बुधः। अथैवम् अखिललोकपाललामोऽपि विलक्षणैर्जडबद अवधूतभेष भाषाचरितैर्विलक्षित भगवत प्रभावो योगिनां साम्पराय अविधि मनुष्यक्षयन् स्वकलेवरं जिहासुरात् मन्यात् मानमसं व्यवहितम् अनर्थान्तरभावेनान्वीक्षमाण उपरतानुवृत्तिरुपराम तस्य हा वा एवं मुक्तलिंगस्य भगवत ऋषभस्य योगमाया वासनया देह इमां जगतीम् अभिमानाभासेन संक्रममाणः
कोङ्क वेङ्कुट कान्दक्षिण कर्णाटकान्देशान् यदृच्छयोपगतः कुटकाचलोपवन आश्रिकृताश्म कवल उन्माद एव मुक्त मूर्धजो संवीत एव विचचार। अथ समीर वेग विधूत वेणु विकर्षण जातो ग्रदावानल स्तद वनमाले लिहानः सह तेन ददाह। यस्य किलानुचरितम् उपाकर्ण्य कोङ्कवेङ्ककुटकानां राजर्हन्नाम् उपशिक्ष्य कलावधर्म उत्कृष्यमाणे भवितव्येन विमोहितः स्वधर्मपथ मुक्तो भयम् अपहाय कुपथ पाखण्डम् असमञ्जसं निज मनीषया मन्दः सम्प्रवर्तयिष्यते। येन हावाव कलौ मनुजापसदा देवमाया मोहिताः स्वविधिनियोग शौचचारित्रविहीना देवहेलनान्यपव्रतानि निज निजेच्छया ग्रहणाना अस्नाना आचमना शौच केशोल्लुञ्चन आदीनि कलिनाम धर्म बहुलेनोपहत धियो ब्राह्मण यज्ञ पुरुष लोक विदूषकाः प्रायेण भविष्यन्ति। ते च ह्यार्वाक्तनया निज लोक यात्र यान्ध परंपरया अस्वस्थास्तमस्यन्धे स्वयमेव प्रपतिष्यन्ति। अयम् अवतारो रजसोपप्लुतकैवल्योपशिक्षणार्थः तस्यानुगुणान् श्लोकान् गायन्ति। अहो भुवः सप्त समुद्रवत्या द्वीपेषु वर्षेष्वधिपुण्यमेतत् गायन्ति यत्रत्य जना मुरारेः कर्माणि भद्राण्यवतारवन्ति। अहो नुवंशो यशसावदातः प्रैर्यव्रतो यत्र पुमान् पुराणः कृतावतारः पुरुषः स आद्यश्चचार धर्मं यद् कर्म हेतुम्। को न्वस्य काष्ठां परोऽनुगच्छे न मनोरथेनाप्यभवस्य योगी यो योगमायाः स्पृहत्युदस्ता ह्यसत्तया येन कृतप्रयत्नाः। इति हा इष्म सकल वेद लोक देव ब्राह्मण गवां परम गुरोर्भगवत् ऋषभाख्यस्य विशुद्धाचरितम् ईरितं पुंसां समस्त दुश्चरिताभिहरणं परम महामंगलायनम् इदम् अनुश्रद्धयोपचयितयानुशृणोत्याश्रावयति वावहितो भगवति तस्मिन् वासुदेव एकान्ततो भक्तिरनयोरपि समनुवर्तते। यस्यामेव कवये आत्मानं विरतं विविध व्रजन संसार परितापोपतप्यमानम् अनुशवनं स्नापयन्तस्तयैव परया निवृत्तया ह्यपवर्गम् आत्यन्तिकं परं पुरुषार्थम् अपि स्वयम् आसादितं नो एवाद्रियन्ते भगवदीयत्वेनैव परिसमाप्त सर्वार्थाः। राजन्पतिर्गुरुरलं भवतां यदूनां देवं प्रियः कुलपति क्व च किङ्करो वः अस्त्वेव मंग भगवान् भजतां मुकुन्दो मुक्तिं ददाति करहिचित् स्म न भक्तियोगं नित्यानुभूतनिजलाभ निवृत्ततृष्णः श्रेयस्तद्रचनया चिरसुप्तबुद्धे लोकस्य यः करुणया भयमात्मलोकम् आख्यान्नमो भगवते ऋषभाय तस्मै। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे ऋषभदेवानुचरिते षष्ठोऽध्यायः। बोलो वृंदावन बिहारी लाल की जय।
द्वितीय दिवस की कथा आज पूर्ण हो चुकी है। कल से तृतीय दिवस की कथा प्रारंभ होगी। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविंदम तुभ्यमेव समर्पयेत्। श्री सुखदेव जी महाराज की जय। श्री व्यास जी महाराज की जय। अपने गुरु माता पिता की जय। आज के आनंद की जय। जय जय श्री सीताराम। जय जय श्री राधे। हर हर महादेव। संत समाज की जय।